गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं तृतीयस्कन्धः नवमोऽध्यायः। अथ ब्रह्मोवाच ज्ञातोऽसि मेद्य सुचिरात् ननु देहभाजां न ज्ञायते भगवतो गतिर्यवध्यं नान्यत्वदस्ति भगवन्नपि तन्न शुद्धं माया गुणव्यतिकराद्यद्धुरुर्विभासि रूपं यथेत्तदवबोधरसोदयेन शश्वन्निवृत्ततमसः सदनुग्रहाय आदौ गृहीतमवतारशतैकबीजम् यन्नाभिपद्मभवनात् अहमाविरासम् नातः परं परमयद्भवतः स्वरूपम् आनन्दमात्रमविकल्पमविद्धवर्चः पश्यामि विश्वसृजम् एकमविश्वमात्मन् भूतेन्द्रियात्मकमधस्थ उपाश्रितोऽस्मि दत्त्वा इदं भुवनमङ्गलमङ्गलाय ध्याने स्मनो दर्शितं तवोपासकानां तस्मै नमो भगवते अनुविधेम तुभ्यं यो नाद्भृतो नरकभाग्भिरसत्प्रसङ्गैः ये तु त्वदीयचरणाम्बुजकोशगन्धं जिघ्रन्ति कर्णविवरैर्श्रुतिवातनीतं भक्त्या गृहीतचरणः परया च तेषां नापैषिनाथ हृदयामुरुहात् स्वपुंसां तावद्भयं द्रविणगेह सुहृन्निमित्तं शोकः स्पृहा परिभवो विपुलश्च लोभः तावन्ममेत्यसधवग्रहार्तिमूलम् यावन्न तेऽङ्घ्रिमभयं प्रवृणीत लोकः दैवेन ते हतधियो भवतः प्रसङ्गात् सर्वाशुभोपशमनाद् विमुखेन्द्रियाये कुर्वन्ति कामसुकलेशलवाय दीना लोभाभिभूतमनसो कुशलानि शश्वते क्षुत्रुद्धातुभिर्यिमामुरर्त्यमाणाः शीतोष्णवातवर्षैरितरेतराच्च कामाग्निनाच्युतरुषा च सुदुर्भरेण सम्पश्यतो मनवुरुक्रमसीधते मे यावत् पृथक्त्वम् इदमात्मन इन्द्रियार्थ मायाफलं भगवतो जनयेष पश्येत् तावत् न संसृतिरसौ प्रतिसङ्क्रम्येत व्यर्थापि दुःखनिवहं वहति क्रियार्था अज्ञापृतार्थकरणा निशिनिश्चयाना नानामनोरथधिया क्षणभग्ननिद्राः दैवागतार्थरचना ऋषयोऽपि देव युष्मत्प्रसङ्गविमुखा इह संसरन्ति त्वं भावयोगपरिभावितहृत्सरोज आस्ते श्रुत्यक्षितपतो ननु नाथ पुंसां यद्यद्धियात उरुगाय विभावयन्ति तत्तद् वपुः प्रणयसे सदनुग्रहाय नाति प्रसीदति ततोपचितोपचारैः आराधितः सुरगणैर्हृदि बद्धकामैः यत्सर्वभूतदयया सदलव्ययैको नानाजनेष्ववहितः सुहृदन्तरात्मा पुंसां मतो विविधकर्मभिरध्वराध्यैः दानेन चोग्रतपसा व्रतचर्यया च आराधनं भगवतस्तव सत्क्रियार्थो धर्मोऽर्पितः कर्हि चेद्
द्रियते न यत्र शश्वत्स्वरूपमहसैव निपीतभेद मोहाय बोधदिशनाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला रासाय ते नम इदं चक्रुमीश्वराय यज्ञावतारगुणकर्म विडम्बनानि नामानि योऽसु विगमे विवशा गृह्णन्ति तेनैकजन्मशमलं सहसैव हित्वा संयान्त्यापावृतमृतं तमजं प्रपद्ये यो वागं च गिरिशश्च विभुः स्वयं च स्थित्युद्भवप्रलयहेतवात्ममूलं भित्त्वा त्रिपाद्वहृदयेक उरुप्ररोगः तस्मै नमो भगवते भुवनद्रुमाय लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावधस्य बलवान् इह जीविताशां सत्यश्चिनध्यनिमिषाय नमोऽस्तु तस्मै यस्माद्बिभेम्यहमपि द्विपरार्धतिष्ण्यम् अध्यासितः सकललोकनमस्कृतं यत् तेपे तपो बहुसवो अवरुरुत्समानः तस्मै नमो भगवते आदिमकाय तुभ्यं तिर्यं मनुष्यविबुधादिषु जीवयोनिषु आत्मेच्छयात्मकृतसेतुपरित्सयायः रेमे निरसरतिरप्यवरुद्धदेहः तस्मै नमो भगवते पुरुषोत्तमाय यो अविद्ययानुपहतोऽपि दशार्धवृत्त्या निद्रां वोवाग जठरीकृतलोकयात्रः अन्तर्जले कशिपुस्पर्शानुकूलां भीमोर्मिमालिनि जनस्य सुखं विवृण्वन् यन्नाभिपद्मभवनादहमासमीढ्य लोकत्रयोपकरणो यदनुग्रहेण तस्मै नमस्त उदरस्थ भवाय योग निद्रावसानविकसन्नलिने क्षणाय सोऽयं समस्तजगतां सुहृदेगात्मा तत्त्वेन यन्मृडयते भगवान् भगेन तेनैव मे दृशमनुस्पृशताद् यताकं स्रक्ष्यामि पूर्ववदिदं प्रणतप्रियोऽसौ येष प्रपन्नवरदो रमयात्मशक्त्या यद्यत् करिष्यति गृहीत गुणावतारः तस्मिन् स्वविक्रमम् इदं सृजतोऽपि चेतो युञ्जीत कर्मशमलं च यथा विजह्याम् नाभिहृदाद्यिह सतोऽम्बसि यस्य पुंसो विज्ञानशक्तिरहमासमनन्तशक्तेः रूपं विचित्रम् इदमस्य विवृण्वतो मे मारीरिशिष्टनिगमस्य गिरां विसर्गः सोऽसावदभ्रकरुणो भगवान् विवृद्ध प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्थाय विश्वविजयाय च नो विषादं माध्व्याघ्रिराभनयतात् पुरुषः पुराणः मैत्रेय उवाच स्वसम्भवं निशाम्येवं तपो विद्यासमाधिभिः यावन्मनोवचस्तुत्वा विरराम स किन्नवते अथा बिभ्रेतमन्वीक्ष्य ब्रह्मणो मधुसूदनः विषण्णचेतसं तेन कल्पव्यतिकराम्भसा लोकसंस्थानविज्ञान आत्मनः परिकिध्यतः तमाहाघादया वाचा कश्मलं शमयन्निव श्रीभगवानुवाच मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह
मया पातितं ह्यग्रे यन्मां प्रार्थयते भवान् भूयस्त्वं तपातिष्ठ विद्यां चैव मधाश्रयां ताभ्याम् अन्तर्हृदि ब्रह्मन् लोकान् द्रक्ष्यस्याभावृतान् तत आत्मनि लोके च भक्तियुक्तः समाहितः द्रष्टासि मां ततं ब्रह्मन् मयि लोकां स्वामात्मनः यदा तु सर्वभूतेषु दारुष्वग्निम् इव स्थितं प्रतिचक्षीत मां लोको जडिया तर्ह्येव कश्मलम् यथा रहितमात्मानं भूतेन्द्रियगुणाशयैः स्वरूपेण मयोपेतं पश्यन् स्वराज्यमृच्छति नानाकर्मवितान्येन प्रजा बह्वीः सिसृक्षतः नात्मावसीदत्यस्मिंस्ते वर्षीयान् मदनुग्रहः ऋषिं माध्यं न पध्नाति पापीयान् त्वां रजो गुणः यन्मनोमयि निर्बद्धं प्रजाः संसृजतोऽपि ते ज्ञातोऽहं भवता त्वद्य दुर्विज्ञेयोऽपि देहिनां यन्मां त्वं मन्यसे युक्तं भूतेन्द्रियगुणात्मभिः तुभ्यं मद्वि चिकित्सायाम् आत्मा मे दर्शितो बहिः नाळेन सलिले मूलं पुष्करस्य विचिन्वतः यच्च कर्ताङ्गमत्स्तोत्रं मत्कथाभ्युदयाङ्कितं यद्वा तपसि ते निष्ठा स एष मदनुग्रहः प्रीतोऽहमस्तु भद्रं ते लोकानां विजयेच्छया यतस्तौषीर्गुणमयं निर्गुणं मानुवर्णयन् य एतेन पुमान् नित्यं स्तुत्वा स्तोत्रेण मां भजेत् तस्याशु सम्प्रसीदेयं सर्वकामवरेश्वरः पूर्तेन तपसा यज्ञैः दानैर्योगसमाधिना राद्धं निःश्रेयसं पुंसां मत्प्रीतिः तत्त्वविन्मतम् अहम् आत्मात्मनां दातः प्रेषः सन्प्रेयसामपि अतो मयि रतिं कुर्याद् देहाधिर्यत्कृते प्रियः सर्ववेदमयेनेदम् आत्मनात्मात्मयोनिना प्रजाः सृजयता पूर्वं याश्च मय्यनुशेरते मैत्रेय उवाच तस्मा एवं जगत्श्रेष्ठे प्रधानपुरुषेश्वरः व्यज्येदं स्वेन रूपेण कञ्चनाभस्तिरोदधे ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे नवमोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।